a composition by Sri Bhadrachala Ramadasu in Ragam Nasika Bhushini set to Aditalam. The Kirtana will be presented by Aditi Oh, I got it wrong. I'm sorry. Thank you. Correction. It's the Kirtana by Anamacharya in Raga Nasika Bhushini set to Aditalam. This Kirtana will be presented by Aditi Natarajan. Aditi will be accompanied by Sushila Narasimhan on violin, Prabhav on mridangam and Satya on ghatam.
राममिन्दीवरश्यामम् राममिन्दीवरश्यामम् परात्परधामम् सुरसार्वभौमम् राममिन्दीवरश्यामम् परात्परधामम् सुरसार्वभौमम् भजे राममिन्दीवरश्यामम् परात्परधामम् सुरसार्वभौमम् भजे राममिन्दीवरश्यामम् सीतावनिता समेतं पीतवानरबलव्रातं सीतावनिता समेतं पीतवानरबलव्रातं पूतकौसल्या सञ्जातं पूतकौसल्या सञ्जातं वीतभीतमौनिवेद्योतं भूतकौसल्या सञ्जातं वीतभीतमौनिवेद्योतं राममिन्दीवरश्यामम् वीरं रणरङ्गधीरं सार्वधर्मकुलोद्धारम् वीरं रणरङ्गधीरं सार्वधर्मकुलोद्धारं क्रूरदानवसंहारं क्रूरदानवसंहारं शूरधाराचारसुगुणोदारं क्रूरदानवसंहारं शूरधाराचारसुगुणोदारं राममिन्दीवरश्यामम् पावनं भक्तसेवनं दैविकविहगवदावनं पावनं भक्तसेवनं दैविकविहगवदावनं रावणानुजसञ्जीवनं रावणानुजसञ्जीवनं श्रीवेङ्कटपरिचितभावनं रावणानुजसञ्जीवनं श्रीवेङ्कटपरिचितभावनं राममिन्दीवरश्यामम् परात्परधामम् सुरसार्वभौमम् भजे राममिन्दीवरश्यामम् भजे राममिन्दीवरश्यामम् भजे राममिन्दीवरश्यामम्